श्रीः श्रीमदे रामानुजाय नमः श्रीमदे निगमान्तमहादेशिकाय नमः श्रीसूक्तं श्रीरङ्गरामानुजमहादेशिकाय नमः हिरण्यवर्णां हरिणीं स्वर्णरज स्वर्णरजदस्रजां हिरण्यवर्णां हरिणीं स्वर्णरजतस्रजां चन्द्रां गिरण्मयीं लक्ष्मीं जातवेतो म आवघ तां म आवघ जातवेतो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानघम् अश्वपूर्वां रदमद्यां हस्तिनादप्रबोधिनीं श्रियं देवी मुभये श्रीर्मादेवी जुषतां कां सुस्मितां हिरण्यप्राकारा मात्रां ज्वलन्तीं तृप्तां दर्पयन्तीं बद्मे स्थितां बद्मवर्णाम् ो भक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां बद्मनेमीं चरणमघं प्रबत्ये लक्ष्मीर्मेनस्यतां त्वां वरुणे आदित्यवर्णेतभसोदि जातो वनस्पतिस्तव वृक्षोदभिल्वघा तस्य पलानि तपसानोदन्धु मायान्धराया च बाह्या अलक्ष्मीः उबै तु मां देवसकीर्तिश्च बुदोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं मृत्तिं ददातु मे श्रुविपाशामलां ज्येष्ठामलक्ष्मीर्नासाम्यहम् अबुधिमसंवृत्तिं च सर्वां निर्नुदमे गृहात् कन्दत्वारां दुरादर्शां नित्यपुष्टां करिषिणीं ईश्वरी कं सर्वभूतानां तामिहो भगवये श्रियम् मनस काममागूतिं वासः पशूनां रूपमन्नस्य मयि श्रीश्रयतां यसगा कर्तमेन प्रजाभूता मयि सम्भवगत्तमं श्रियं वासय मे कुले मातरं बद्ममालिनी हा भसृजन्धु स्निग्धानि च गृहे ीचदेवीमादरं श्रियं वासय मे कुले आर्त्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतोम आवह आर्त्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं तां म आवह जातवेतो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं प्रपूतं कावो स्वान्, विन्तेयं पुरुषानघम् बद्मप्रिये बमिनि बत्मालये बद्मालये बद्मदलाय दाक्षि विश्वप्रिये विष्णुमनोनुकूले पद्मादपद्मं मयि सन्निधस्व श्रिये जद्रिय आ निर्याय वयो जनितृप्यो ददातु श्रियं वसाना अमृतत्वमायन् भवन्ति समिता विदत्योन् श्रियये वैनं तत् श्रियामाददानि सन्दमृजा वशकृत्यम् सन्दत्तं सन्दीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्तिन्यै च धीमहि तन्नो लक्ष्मीप्रचोदयात् इति श्रीसूक्तं समाप्तं सर्वं श्रीकृष्णार्पणमस्तु अडियिन रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु